ॐ श्री गणेशाष्टकम्। ॐ श्री गणेशाय नमः। सर्वे ऊचुः। यतोऽनन्तशक्तेरनन्ताश्च जीवा, यतो निर्गुणाद् प्रमेया गुणास्ते, यतो भाति सर्वं त्रिधा भेदभिन्नं, सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत्सर्वमेतत्, तथाब्जासनो विश्वगो विश्वगोप्ता, तथेन्द्रादयो देवसङ्घा मनुष्या, सदा तं गणेशं नमामो भजामः। यतो वह्नि भानुभवो भूर्जलं च, यतः सागराश्चन्द्रमा व्योमवायुः, यतः स्थावरा जङ्गमा वृक्षसङ्घा, सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरा यक्षसङ्घा, यतश्चारणा वारणा श्वापदाश्च, यतः पक्षिकीटा यतो विरुधश्च, सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषिकाः स्युः, यतो विघ्ननाशो यतः कार्यसिद्धिः, सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो, यतो भक्तविघ्नास्तथानेकरूपा, यतः शोकमोहो यतः काम एव, सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव, धराधारणेनेकरूपे च शक्तः, यतोऽनेकधा स्वर्गलोकाहिनाना, सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः, सदा नेति नेतीति यत्ता गृह्णन्ति, परं ब्रह्मरूपं चिदानन्दभूतं, सदा तं गणेशं नमामो भजामः। फलश्रुति। श्रीगणेश उवाच। पुनरुचे गणाधीशः, श्रोत्रमेतत्पठेन्नरः, त्रिसन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम्, अष्टवारं चतुर्थ्यां तु सूष्टसिद्धिर्वाप्नुयात्। यः पठेन्मासमात्रं तु दशवारं दिने दिने, समोचये द्वन्द्वगतं राज वद्यं न संशयः। विद्याकामो लभेद्विद्यां, पुत्रार्थी पुत्रमाप्नुयात्। वाञ्छितां लभते सर्वान्, एकविंशतिवारतः। यो जपेत् पर्या भक्त्या गजानन परो नरः, एवमुक्त्वा ततो देवश्चान्तर्धानगतः प्रभुः। इति श्रीगणेशपुराणे उपासनाखण्डे श्रीगणेशाष्टकं सम्पूर्णम्। ॐ